अर्हादद्युम्मद्विभाति क्रतुम्बञ्जनेषु यद्दिद्यच्छवसरुद्रप्रजात तदस्मासु द्रविणं देहि चित्रम्। यत्र्यो अर्हादद्युम्मद्विभाति क्रतुम्बञ्जनेषु यद्दिद्यच्छवसरुद्रप्रजात तदस्मासु द्रविणं देहि चित्रम्। यत्र्यो अर्हादद्युम्मद्विभाति क्रतुम्बञ्जनेषु
रुद्रप्रजात तदस्मासु द्रविणं देहि चित्रम्। ॐ बृहस्पते अति यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवस रुद्रप्रजात तदस्मासु द्रविणं देहि चित्रम्। ॐ बृहस्पते अति यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवस रुद्रप्रजात तदस्मासु द्रविणं देहि चित्रम्। ॐ बृहस्पते अति यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवस रुद्रप्रजात तदस्मासु द्रविणं देहि चित्रम्। ॐ बृहस्पते अति यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवस रुद्रप्रजात तदस्मासु द्रविणं देहि चित्रम्। ॐ बृहस्पते अति यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवस रुद्रप्रजात तदस्मासु द्रविणं देहि चित्रम्। ॐ बृहस्पते अति यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवस रुद्रप्रजात तदस्मासु द्रविणं देहि चित्रम्। ॐ बृहस्पते अति यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवस रुद्रप्रजात तदस्मासु द्रविणं देहि चित्रम्। ॐ बृहस्पते अति यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवस रुद्रप्रजात तदस्मासु द्रविणं देहि चित्रम्। ॐ
यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यद्दित्यच्छवसरुद्रप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यद्दित्यच्छवसरुद्रप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यद्दित्यच्छवसरुद्रप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यद्दित्यच्छवसरुद्रप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यद्दित्यच्छवसरुद्रप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यद्दित्यच्छवसरुद्रप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु
स्वस्वरूपम्